दशकं भक्ति भक्तिप्रार्थनां पठन्दो नामानि प्रमदभरसिन्धौ निबदिताः स्मरन्दो रूपं ते वरद कथयन्दो गुणकथाः चरन्दो ये भक्ताः त्वयि खलु रमन्दे परममोन् अहं धन्यान् मन्ये समधिगदसर्वाभिलषितान् गद क्लिष्टं कष्टं तव चरणसेवारसभरे अनासक्तं चित्तं भवति बद विष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नाम निबहान् अहं गायं गायं कुहचन विवस्यामि विजने कृपाते जाता चेत् किमिव नखिलेभ्यं तनुभृदां मदीयक्लेशौख प्रशमनदशानाम कियती न के लो के लोकेस्मिन् अनिशमयि शोकाभिरहिताः भवभक्ता मुक्ताः सुखगतिम् असक्तापि दधते मुनिप्रौढारूढाः जगदि खलु गूढात्मगदयो भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः चरन्दीशस्वैरं सददपरिनिर्भादपरचित् सदानन्दाद्वैतप्रसर परिमग्ना किमपरम् भवद्भक्तिस्फीदा भवतु मम सैव प्रशमयेत् अशेषक्लेशौखम् न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिः तव नैगमवजः भवेन्मिथ्या रद्ध्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारुढा चेत् अखिलपरितावप्रशमनी पुनश्चान्दे स्वान्दे महानन्दाद्वैदं दिशति किमदप्रार्थमपरं विधूय क्लेशान्मे कुरुचरणयुक्मं धृदरसं भवतौ करमपि च दे पूजनविधौ भवन्मूर्त्यालोके नयनम् धते पादतुलसी परिख्राणे ख्राणम् श्रवणमभिदे चारु चरिदे प्रबोधाथिव्याधि प्रसभचलिदे मामगहृदि त्वदीयं तत्रूपं परमरसचिद्रूपमुदयात् उदञ्जद्रोमाञ्जो गळिदबहुवर्षाश्रुनिबहो यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गे गाधीश त्वयि खलु पराञ्जोऽपि सुखिनः भव स्नेहीसोऽहम् सुबहु परितप्येज किमिदम् अकीर्तिस्ते मा भूत्वरद गदभारं प्रशमयन् भवद्भक्तो सं झटिति कुरु मां कं सदमना किमुक्तेर्भूयोभिः तव हि करुणा यावदुदयात् तावद्देव पुरक्लोक्ते पादे वरदा तव नेष्यामि दिवसान् यथा शक्तिव्यक्तं नतिनुदिनिषेवा विरचयन् शरणम्